श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अनन्याश्चिन्तयन्तो माम् अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अंदरि योगक्षेमालु नेने चूसुकुंटानु इतर आलोचनलु लेकुंडा नन्ने निरंतरमु अनन्य भक्तितो पूजिंचु भक्तुल योक्क योगक्षेममुलनु नेने स्वयंगा चूसुकुंटानु I take care of all the creatures in the universe. To those men who worship me alone, thinking of no other, of those ever united, I secure what is not already possessed and preserve what they already possess.